हिरण्याक्षः हिरण्यकशिपुः च सहोदरौ स्तः। भगवान् नारायणः वराहावतारं स्वीकृत्य हिरण्याक्षं मारयति। अतः नारायणस्य वधाय हिरण्यकशिपुः निश्चयं करोति। तदर्थं वरलाभाय सः घोरं तपः करोति। तस्य तपसा प्रसन्नः ब्रह्मदेवः तस्मै वरं यच्छति। दिने वा रात्रौ वा भूमौ आकाशे पाताले वा मनुष्येण मृगेण वा भवनस्य अन्तः भवनात् बहिः वा तस्य मरणं मा भवतु इति अस्ति वरः। त्रयः अपि लोकाः तं दृष्ट्वा भीताः भवन्ति। वरलाभेन अहङ्कारी सः अहमेव ईश्वरः इति चिन्तयति। अद्य आरभ्य नारायणाय नमः इति मन्त्रं मा जपन्तु, हिरण्याय नमः इति एव वदन्तु इति सः आज्ञापयति। हिरण्यकशिपोः पुत्रः प्रह्लादः तु भगवतः नारायणस्य उत्तमः भक्तः भवति। नारायणाय नमः, नारायणाय नमः, नारायणाय नमः। पुत्र, त्वम् इदं किम् उच्चरसि? ताता, अहं लोकनाथं नारायणं भजामि। नारायणः लोकनाथः? तत्कथम्? अहं खलु लोकस्य नाथः। ताता, तदा मा वदतु। नारायणः विश्वस्य नाथः अस्ति। हिरण्याय नमः इति जपं करोतु, नो चेत्? नहि ताता, अहं सकललोकरक्षकं नारायणम् एव भजामि। विष्णुः सकललोकरक्षकः इति? किं सः विष्णु मत्तः अपि बलवान्? आम् ताता, सः एव सर्वशक्तः, लोकरक्षणाय सदा निरतः भवति। तव नारायणः कुत्र अस्ति? ताता, नारायणः तु सर्वत्र अस्ति। तृणे अस्ति, आकाशे अस्ति, कणे कणे च अस्ति। अस्मिन् स्तम्भे अस्ति किम्? निश्चयेन सः सर्वत्र अस्ति ताता। तर्हि पश्यामि। नारायणाय नमः, नारायणाय नमः, नारायणाय नमः। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं
मृत्योर्मृत्युं नमाम्यहम्। സർവമംഗളാനി ഭവന്തു. നാരായണായ നമ. നാരായണായ നമ. നാരായണായ നമ.